नमः। सर्वं हि एतद् भवान् वेद भूतभव्य भवत्प्रभुः करामलकवत् विश्वं विज्ञानावसितं तव एतदपि उक्तम्। ततेतत् सर्वमुच्यते यद्विज्ञानो यदादारो यत्परस्त्वं सर्वं ह्येतद् भवान् वेद मम वक्तव्यांशे तव तत्त्वज्ञानम् अस्ति अतः न जानामि इति न वाच्यम्। इदानीं शुकाचार्यः नारदं प्रति एवं वदति। नारदः ब्रह्माणम् उद्दिश्य एतत् सर्वं कथयति। नारद उवाच इति प्रारब्धं ब्रह्माणम् उद्दिश्य वदति। अतः इदानीं वदति, हे ब्रह्मन्, भवान् तु सर्वं जानाति भवान्, अतः मया यद् वक्तव्यम् इति प्रार्थना क्रियते तदानीं अहं न जानामि इति कदापि मा वदतु। भवान् सर्वं वेत्ति, मम वक्तव्यांशे तव तत्त्वज्ञानम् अस्ति एव, अत्र निश्चयोऽस्ति मम, अतः न जानामि इति न वाच्यम् इति एतदुच्यते। सर्वं हि एतद् भवान् वेद, सर्वं हि एतद् भवान् वेद, यद्यद् ज्ञातव्यम् इति जगति वर्तते तत्त्वज्ञानं तत्सर्वमपि तत्त्वज्ञानं भवान् वेद, भवान् जानाति, त्वं वेत्सि, भूतभव्य भवत्प्रभुः तदेव उच्यते। एतन्मां प्रति वक्तव्यं, भवान् वेद। कुतः, किं कारणम् इति चेत् यस्मात् भूतम् एतावत्पर्यन्तम् उत्पन्नं यज्जगत् वर्तते, अनन्तरं भव्यम् उत्तरत्र जनिष्यमाणं यद्वर्तते, अनन्तरं भवत् इदानीं यत् वर्तते, तस्य सर्वस्यापि जगतः त्वं प्रभुः यतः त्वमेव स्वामी वर्तते, अतः तव विशिष्टज्ञानं वर्तते एव। तव विशिष्टज्ञानेनैव इदं विश्वं सर्वशास्त्रं वेद्यं परम् अपरञ्च तत्त्वं करतलामलकवत् अवसितं, करतलामलकवत् सर्वं पश्यति भवान्, अतः तस्मात् सर्वम् एतद् मम वक्तव्यम्, सर्वं त्वया ज्ञातं वर्तते, करतलामलकवत् विश्वं विज्ञान अवसितं तव, तव विज्ञानेन अर्थात् विशिष्टज्ञानेन तव करतलामलकवत्, करतले यदि आमलकं भवति अस्माकं, पूर्णरूपेण अस्माभिः करतलगत आमलकस्य दर्शनं कर्तुं शक्यते, तद्वदेव भवान् विशिष्टज्ञानवान् असि त्वम्, अतः त्वं करतलामलकवत् सर्वं परापर तत्त्वज्ञानं सर्वं भवान् जानाति, त्वं वेत्सि इति मम अवसितं निश्चितम्, अतः भवान् मां प्रति सर्वं तत्त्वज्ञानं प्रयच्छतु इति प्रार्थनां नारदः ब्रह्माणम् उद्दिश्य कृतवान्। यद्विज्ञानो यदादारो यत्परस्त्वं यदात्मकः एकसृजति भूतानि भूतैरेव आत्ममायया। तदधिकं ज्ञातुं पूर्वपक्षं दर्शयति। इदानीं बहुविज्ञातव्यं वर्तते नारदस्य, अतः एवमेव नारदः ब्रह्माणम् उद्दिश्य वदति, यद्विज्ञानः यदाधारः यत्परस्त्वं यदात्मकः एकसृजति भूतानि भूतैरेव आत्ममायया। यद्विज्ञानः अर्थात् यस्मात् तव इदं विज्ञानं तत्त्वज्ञानं सम्पन्नं, यद्विज्ञानः अनन्तरं यदाधारः, अनन्तरं भवतः अपि यः पुरुषः आधाररूपेण वर्तते, अनन्तरं यत्परस्त्वं
यः पुरुषः भवतोऽपि अत्युत्तमः सर्वोत्तमः वर्तते, श्रेष्ठो वर्तते, अनन्तरं यदात्मकः यः पुरुषः तव स्वामी वर्तते, तादृश हरेः महिमानं मां प्रति इदानीं वद। यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः तत्तु महिमानं मां प्रति वद इति अन्वयः। परन्तु इदानीं मम सन्देहो वर्तते। कः सन्देहः इति चेत् पञ्चभूतैः युक्तम् इदं चराचरात्मकं विश्वम्, इदं विश्वं चराचरात्मकं वर्तते, पञ्चभूतैः निर्मितं वर्तते। एतद् विश्वं स्वाधीनं किल तव, अर्थात् प्रकृत्या स्वेच्छया भवानेव एतत् सर्वं विश्वं सृष्टवान् किल, स्वतन्त्ररूपेण भवानेव एतद् विश्वं सृजति वा इति प्रश्नं करोति। एतद् विश्वं कथं वर्तते? चराचरात्मकं वर्तते, पञ्चभूतैर्निर्मितं वर्तते, प्रकृत्याम् इदं जगत् अस्माकं दृश्यते। एतादृशं दृश्यमानम् इदं जगत् यत् सृष्टं वर्तते तस्य कर्ता भवानेव किल, भवता एव एतद् विश्वं सृष्टं किम्, अहं तु तथैव जानामि इति नारदः ब्रह्माणम् उद्दिश्य वदति। तदेव यद्विज्ञानो यदाधारो यत्परस्त्वं यदात्मकः एकः सृजसि भूतानि भूतैरेव आत्ममायया। एवञ्च जगदाधारं हरिं पृष्ट्वा इदानीं तवैव ज्ञानादिप्रदं कथय इति प्रार्थयते यद्विज्ञानमिति। अर्थात् यद्विज्ञानं नाम यस्मात् तव विज्ञानं भवति, यस्य यः आधारः, यस्य यदात्मकः यत् स्वामिकः त्वं तत्तत्त्वं वद इति पूर्वेण अस्माकम् अन्वयः। एकः सृजति इत्यादिना ब्रह्मण एव सर्वोत्तमत्वं स्वोक्तविरुद्धं नारदः कथं वदति? ब्रह्मणः एव सर्वोत्तमत्वं, यद्यपि भगवान् एव सर्वं सृजति, हरिः अन्यः सर्वोत्तमः वर्तते इति नारदस्य ज्ञानं वर्तते, अथापि किं वदति इदानीम्? एकः भवान् एव एतत् सर्वं सृजति वा इति प्रश्नं करोति। इदानीं नारदः कथं वदति इत्यस्य तद् उच्यते, तस्मात् ब्रह्मणः अधिकं ब्रह्ममुखादेव ज्ञातुं। यद्यपि अयं नारदः ब्रह्मणः ज्ञानप्रदाता विष्णुः, ब्रह्मण एव इदं जगत् सृष्टम्, अर्थात् विष्णुः एव अस्य जगतः आधारः, विष्णुरेव ब्रह्मणोऽपि उत्तमः वर्तते, श्रेष्ठो वर्तते। एवं विष्णुस्वामिकः अयं ब्रह्मा इत्येतत् सर्वं नारदः सम्यक् जानाति। अथापि अज्ञात इव, अज्ञानी इव नारदः ब्रह्माणम् उद्दिश्य प्रश्नं करोति, हे ब्रह्मन्, भवानेव किल स्वतन्त्ररूपेण एतत् चराचरात्मकं समस्तं विश्वं भवानेव सृजति किल इति प्रश्नं कृतवान्। कुतः एवं करोति इति चेत् ब्रह्मा एव स्वयं स्वमुखेनैव नाहम् एतस्य जगतः कर्ता, अन्यः मत्परः अन्यः विष्णुः कृष्णः वर्तते, अहमपि तदधीनः एव, स एव अस्य जगतस्य स्रष्टा वर्तते, उत्पत्तिस्थितिलय नियमन ज्ञानाज्ञान बन्ध मोक्षप्रदः हरिः इति अपरः
मत्तः श्रेष्ठः अन्यः वर्तते इति तन्मुखेनैव एतद्वचनं श्रोतुम् उत्सुकः नारदः ब्रह्माणम् उद्दिश्य एवं वदति, ए भवान् किल स्वतन्त्रः, त्वमेव सर्वं जगत् सृजति किल इति एवं प्रश्नं करोति। यतः अन्येषां ज्ञानं भवेत्। किमिति? साक्षात् अजः इति उच्यते, आद्यः इति उच्यते। प्रथमतः समुत्पन्नः ब्रह्म एव। अतः ब्रह्मा सम्यक् जानाति। अतः ब्रह्मणः मुखादेव विष्णोः श्रीकृष्णस्य सर्वोत्तमत्वं बहिरागच्छेत् इति दृष्ट्या एवं प्रश्नं कृतवान्। ज्ञातं किल? अतः हिरण्यगर्भः समवर्तताग्रे इत्यादि श्रुति तात्पर्य परिज्ञान प्राप्तुम् एतत् सर्वम् उपपादयति। तथा च पूर्वपक्षस्थितेन नारदेन तथोक्तत्वात् न विरोधः। अतः अत्र विरोधः कश्चन नास्ति। त्वमेक एव असहायः एव स्वयं स्वतन्त्रः आत्ममायया स्वेच्छया स्वाधीन प्रकृत्या वा भूतानि चराचराणि भूतैः पंचमहाभूतैः एतद्विश्वं त्वमेव सृजसि किल इति प्रश्नं कृतवान्। आत्मन् भावयसे तानि न पराग् भावसे स्वयं आत्मशक्तिम् अवष्टभ्य सूत्रणाभिरिवाक्लममः तद् उच्यते। एतद् अयं श्लोकः वर्तते किल भवतां पुस्तके? आम् आम् वर्तते वर्तते वा? आत्मन् भावयसे तानि न पराग् भावयेः स्वयम् आत्मशक्तिम् अवष्टभ्य सूत्रणाभिरिवाक्लमः। अत्र एवमुच्यते किञ्चित् ब्रह्मा परा किञ्चित् अन्यथा लिखितम् अस्माकम् ऊर्णनाभिर् ऊर्णनाभिरिवाक्लमः इति वर्तते। आमामाम् तथा च द्वितीयपादे न आत्मशक्तिम् पराभावयन् स्वयं न पराभावयन् स्वयं एतद् वर्तते, अत्र नास्ति, अतः एव पृष्टवान्। पाठान्तरमिति लिखितम् अत्र। आत्मन् भाव परम् इदानीम् एतद् वक्तव्यम्। सृष्ट्वा तानि चराचराणि आत्मन् भावयसे इति वर्तते। आत्मन् इत्यस्य आत्मनि इत्यर्थः। चराचराणि भूतानि सृष्ट्वा आत्मनि अर्थात् आत्मनि सृष्ट्वा इत्यस्य स्वाश्रितानि इत्यर्थः। स्वाश्रितानि तानि सृष्ट्वा तानि पराग् भावयसे स्वयं पराग् भावयेः स्वयम् इति वर्तते। पराग् भावयसे अर्थात् अनन्तरं भावयसे अस्य जगतः पालनमपि भवानेव करोति। अर्थात् सृष्टिकर्ता भवानेव, पालनकर्ता भवानेव। पराक् त्वत्तः बहिः न भावयसे। कैव आत्मशक्तिं स्वसामर्थ्यम् आश्रित्य श्रमरहितः सन् ऊर्णनाभिः यथा तथा। ऊर्णनाभिः यथा अक्लमः अश्रमः श्रमं विना यथा ऊर्णनाभिः तत् सृजति तद्वदेव आत्मशक्तिम् अवष्टभ्य स्वसामर्थ्यम् एव आश्रित्य श्रमरहितः सन् हे ब्रह्मन्
त्वमेव एतज्जगत् सृजति त्वं सृजसि अनन्तरं पालयसि इति अत्र उक्तम्। अतः इदानीम् उच्यते नाहं वेद परं त्वस्मान्नावरं न समं विभो नामरूपगुणैर्भाव्यं सदसत् किञ्चिदन्यतः। एवं ब्रह्मणः सृष्ट्यादिकारणत्वम् उपपाद्य न केवलं जगतः सृष्ट्यादिकारणत्वं त्वयि वर्तते इति अहं वदामि, पुनः अन्यदपि वर्तते। अन्यस्यापि अन्यस्य यः कोऽपि अन्यः अस्य जगतः सृष्टा अन्यः नास्ति इत्यपि उच्यते नारदेन इदानीं। नाहं वेद परं त्वस्मात्, तस्मात् अर्थात् त्वत्तः अन्यः सर्वोत्तमः वर्तते इति नाहं वेद, अहं न जानामि। नावरं न समं विभो, अन्यस्मात् नामरूपगुणैः, नामरूपगुणैः इत्यस्य अर्थः कः? नाम नाम मनुष्य, मनुष्य तिर्यगादि नाम्ना द्विचतुष्पत्वादिरूपेण अत्र नामरूपगुणैः इत्यस्य अयमर्थः। नाम नाम मनुष्य, तिर्यक् प्राणिः, मानवप्राणिः इति उच्यते। एतत् सर्वं नाम इति शब्देन ग्रहणीयम्। एवञ्च मनुष्य तिर्यगादि नाम्ना रूपं नाम किम्? अत्र द्विपादः चतुष्पात् इति वर्तते। द्विपात् भवति पुरुषः, चतुष्पात् प्राणिनः अन्ये पशवः चतुष्पात् इत्युच्यन्ते। अतः चतुष्पत्वादिरूपेण अनन्तरं गुणैः अयं शुक्लः, अयं कृष्णः, अयं पीतः, अयं हरितः इति वर्तते। तादृश शुक्लकृष्णादि गुणैः नामरूपगुणैः तद्विशिष्टतया सदसत् स्थूलं सूक्ष्मं, सत् नाम स्थूलम्, असत् नाम सूक्ष्मम् इत्यर्थः। एवञ्च स्थूलं सूक्ष्मं किञ्चित् किञ्चित् इति वर्तते। किञ्चित् सर्वं जगत् यस्मात् अन्यतः अन्यस्मात् भाव्यम् उत्पाद्यं तदन्यत् वस्तु अस्मात् भवतः परम् उत्तमं न वेद। अन्यस्मात् नामरूपगुणैर्युक्तं यत् विश्वं वर्तते, एतद्विश्वम् अन्यस्मादुत्पन्नम् इति अहं न भावये। अनन्तरं पुनः वदति नारदः, त्वत्तः सर्वोत्तमः अन्यः वर्तते इत्यपि अहं न भावये। त्वद्भवतः परम् उत्तमं न वेद, अवरं नीचं ಅಂದ್ರೆ अन्यस्मात् भवान् अवरः इत्यपि अहं न वेद। समं तव समानः कोऽपि पुरुषः नास्ति, नाहं वेद। तथा च जगदुत्पादकं त्वदुत्तमं त्वत्समं त्वदवरं वा नास्ति प्रमाणाभावात्। अतः भवानेव चराचरात्मकस्य अस्य विश्वस्य स्रष्टा वर्तते, पालनकर्ता स्थितिकर्ता वर्तते, नाशनमपि भवानेव करोति। अतः स्वतन्त्रः पुरुषः भवानेव। त्वत्तः सर्वोत्तमः अन्यः पुरुषः नास्ति इति अहं भावयामि इति नारदः ब्रह्माणम् उद्दिश्य उक्तवान्। नाहं वेद परं तस्मात् नावरं न समं विभो नामरूपगुणैर्भाव्यं सदसत् किञ्चिदन्यतः।
स भवान् अचरत् घोरं यत्तपस्सु समाहितः तेन खेदयसे नस्त्वं परां शङ्कां च यच्छसि। अनन्तरं पुनः प्रश्नं करोति नारदः, परन्तु इयं शङ्का मम मनसि वर्तते। का वा शङ्का इति चेत्, तर्हि एवं ज्ञानवतः तव प्रश्नः किमर्थं तन्मूलभूतसंशय अभावात् इत्यतः इदानीं संशयबीजमपि दर्शयति। इदानीं किमिति तदेव उच्यते, एवं विदोऽपि भवान् सर्वस्य जगतः भवानेव कर्ता, भवानेव पालनकर्ता, लयकर्तापि भवानेव वर्तते। नामरूपगुणैर्युक्तं यद्वर्तते जगत् तत्सर्वस्यापि तत्सर्वमपि जगत् भवदधीनं वर्तते। भवतः सर्वोत्तमः कश्चन पुरुषो नास्ति इत्येव अहं भावयामि इति उक्तवान्। अथापि त्वं किं करोति? सर्वदा भवान् घोरं यत्तपः आचरत् सुसमाहितः, परन्तु सुसमाहितः सम्यक् समाहितो भूत्वा तपः आचरत्। भवान् सम्यक् तपः आचरत्। कम् उद्दिश्य तं भवान् तपः आचरत्? तव तपसः फलं किम्? फलदाता अन्यः कोऽपि वर्तते वा? भवान् अचरत् घोरं यत्तपः अचरत् सुसमाहितः सन्, तेन खेदयसे नस्त्वं परां शङ्कां च यच्छसि। अतः त्वदितरकर्तृसद्भावविषयां शङ्कां च भवानेव यच्छसि। पराशङ्काम् इति क्वचित् पाठः भवति अत्र। त्वदपेक्षया उत्तमविषये मम मनसि इदानीम् आशङ्का जायते। यतः भवान् सुसमाहितः सन् घोरं तपः समाचरितवान्। कम् उद्दिश्य भवान् तपः अकरोत्? तव तपसः फलदाता कः? अन्यः कश्चन उत्तमः भवेदेव। किञ्चित् फलम् एतावत्पर्यन्तं तव न लब्धं, तदर्थं भवान् तपः करोति चेत् तव परिपूर्णता नास्ति इत्यादि रीत्या मम मनसि काचित् शङ्का बाधते। अतः एवं शङ्कामपि प्रयच्छसि। अहं तु भावये भवानेव स्वतन्त्रः स्वेच्छया जगत् करोति इति। अतः मदीयाम् इमां शङ्कां वारयितुं भवानेव समर्थो वर्तते। कृपया मत्शङ्काम् अपनोदय भवान्। अनन्तरं सम्यक् तत्त्वज्ञानं मां प्रति प्रयच्छतु इति नारदः ब्रह्माणम् उद्दिश्य इदानीं प्रश्नं कृतवान्। हरये नमः। श्रीकृष्णार्पणमस्तु। हरे नमः।